कुसुमाभासां पंचमल्यादिवासीं गुरुचन्द्रकारणो मूकामूल्यमालीं दर्शनां तीनुन्नतघटोत्तरी पुस्तकक्षाञ्च वरदं च भयङ्करान् यावतिशङ्करैर्नित्यो मुक्तारण्यमयमन्विताम् ॐ ह्रीं चण्डिकायै नमः। तस्यते दशमाहितो तस्याहं सकलानाथां स्वमहिष्यं संशयं मधुकैटवराशं च महिषासुरघातनां नित्यैश्वन्ति ये तदवात् वधं सुन्दरिसुन्दर अष्टमं च चतुर्दश्यां नवमं चैकचेतसा षष्ठन्ति चैव भक्ता मम महात्ममुत्तमं न तेषां दुष्कृता किञ्चित् दुर्विदोत्याचापद भविष्यति नादानिद्रा न च इरिष्टविरोधितां शत्रुतो न भयमदस्य दस्युतो बाङ्गालतः न शस्तानरतैर्घाया कदाचित् संगरिष्यति तन्महात्म्यमाहात्म्यं प्रतीतव्यं समाहितै श्रोतव्यं च सदा भक्ता परं शस्ता नहीनतः उपसर्गान् शेषंस्तु महामारिसमुद्भवान् तथा त्रिविधमुतदातं माहात्म्यं समयिन्नहं यत्रैतत् पठ्यते सम्यक् नित्यो मायतने मम सर्वाणो तद्विनश्यामि सन्निद्धं तत्र विस्थितं भूरिप्रदानपूजया गृहीतार्ये महोत्सवे सर्वं महोच्चारितं मुच्चारितं श्रद्धुन्निमतः जानता वापि गौरीपूजा तथा कृतां प्रतिष्ठिष्यामविद्या बह्निहोमं तथा कृतां शरत्काले महापूजा क्रियते याचुराशिकी तस्यां महाममाहात्म्यं स्तुत्या भक्तिसमन्वितो सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितो मनुष्यो मत्प्रसादेन भविष्यति न संशय श्रुत्या नमस्तमाहात्म्यं तथा च तुभक्तयो शुभा पराक्रमन्त युद्धेषु जायते निर्भयो पुमान् ह्रीपः संशयमयन्ति कल्याणं च पवज्यते नन्दते च कुलावंशां माहात्म्यमवस्मितां शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने गृहोऽपि च विलासु माहात्म्यं श्रीरामहम् उपसर्गसमयन्ति गृहोऽपि विस्वप्नो निर्भिदष्टं सुस्वप्नो मुपजायते बालग्रहाभिभूतानां बाणानां शान्तिकारकां संघातभेदे च निन्दां मैत्रीकरणमुत्तमां दुर्वृत्तानां शेषाणां बलहानिकरणबलां रक्षभूतपिशाचानां पतनादेवनाशां सर्वं नमाहत्वं नमस्मीनितारकं कुसुमस्वागर्भोगस्य गन्धदीपैर्दशत्कमं निद्राणां भजनैर्भौमै रक्षदीयवरहरनिशिं अन्नैस्त्रीडभोगै क्रोधा निम्नस्फणेनया प्रीतमीप्यते तस्मिन् चक्रीषु चरिते सुते